श्रीभैरवाट्टोत्तरशतनामावळिः रक्तज्वालाझाधरं शशिधरं रक्ताङ्गतेजोमयम् हस्ते शूलकपालपाषठमरुलोकस्य रक्षाकरम् निर्वाणं सुनवाहनं प्रणयनम् आनन्दगोलाहलम्बन्धे भूतपिशाचनाथवटनं क्षेत्रस्य बालं शिवम् ॐ भैरवाय नमः ॐ भूतनाथाय नमः ॐ भूतात्मने नमः ॐ भूतभावनाय नमः ॐ क्षेत्रदाय नमः ॐ क्षेत्रपालाय नमः ॐ क्षेत्रज्ञाय नमः ॐ क्षत्रियाय नमः ॐ विराजे नमः ॐ श्मशानवासिने नमः ॐ कवये नमः ॐ सिद्धाय नमः ॐ सिद्धिदाय नमः ॐ सिद्धसेविताय नमः ॐ कङ्काळरूपाय नमः ॐ कालाय नमः ॐ काष्ठाय नमः ॐ पिङ्कळललोचनाय नमः ॐ बहुनेत्राय नमः ॐ रक्तपात्राय नमः ॐ भर्वाय नमः ॐ स्मरान्तकाय नमः ॐ पावनाय नमः ॐ मांसभोजनाय नमः ॐ त्रिणेत्रकाय नमः ॐ कालकालाय नमः ॐ तनवे नमः ॐ कट्टपाणये नमः ॐ दिगम्बराय नमः ॐ ईशपुत्राय नमः ॐ शूपाणये नमः ॐ भीरवे नमः ॐ भूप्रलोचनाय नमः ॐ नागहाराय नमः ॐ नागपाशाय नमः ॐ व्योमगेशाय नमः ॐ कपालभृदे नमः ॐ कपालमालिने नमः ॐ कामाय नमः ॐ कमनीयाय नमः ॐ कलानिधये नमः ॐ प्रतिभानवे नमः ॐ धान्यपतये नमः ॐ योगिनीपतये नमः ॐ धनदाय नमः ॐ भूतपाय नमः ॐ योगाय नमः ॐ ज्वलनेत्राय नमः ॐ त्रिलोकपालाय नमः ॐ धाय नमः ॐ त्रिनेत्रतनयाय नमः ॐ त्रिशिखाय नमः ॐ वटकवेशाय नमः ॐ कान्ताय नमः ॐ शान्तजनप्रियाय नमः ॐ खवाङ्गधारिणे नमः ॐ धूर्ताय नमः ॐ प्रभवे नमः ॐ पशुपतये नमः ॐ भूताद्यक्षाय नमः ॐ भिक्षुकाय नमः ॐ परिपालकाय नमः ॐ वटुकाय नमः ॐ हरिणाय नमः ॐ पाण्डुलोचनाय नमः ॐ शान्ताय नमः ॐ शान्तिय नमः ॐ शुद्धाय नमः ॐ प्रशान्ताय नमः ॐ शङ्करप्रियाय नमः ॐ बान्धवाय नमः ॐ अट्टमूर्तये नमः ॐ नागयज्ञोपवीतिने नमः ॐ अट्टाधाराय नमः ॐ षटाधाराय नमः ॐ अनीशाय नमः ॐ ज्ञानचक्षुषे नमः ॐ तपोमयाय नमः ॐ ज्ञानमयाय नमः ॐ भूतराजाय नमः ॐ भूतराय नमः ॐ दैत्यहारिणे नमः ॐ मुण्डिने नमः ॐ सर्वशक्तिशिवाय नमः ॐ शुद्धाय नमः ॐ पराक्रमाय नमः ॐ वश्याय नमः ॐ सर्वोपद्रवनाशनाय नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ वैद्याय नमः ॐ दुःखा नमः ोधग्ने नमः ॐ सारमेयाय नमः ॐ भस्माङ्गाय नमः ॐ प्रेतबाहवे नमः ॐ अनाधिभूताय नमः ॐ भीमाय नमः ॐ सर्पभूषणाय नमः ॐ शक्तिहस्ताय नमः ॐ कामचारिणे नमः ॐ खर्गाय नमः ॐ पापौद्धनाशणाय नमः ॐ सुरेश्वराय नमः ॐ दण्डधारिणे नमः ॐेचराय नमः ॐ रक्तलोचनाय नमः ॐ भक्तानुग्रहकारिणे नमः ॐ भक्तरक्षणाय नमः